Hare Krishna. Today I will be reciting Rama Raksha Stotram, a beautiful text by Vishwamitra Rishi, who is also called as Buddha Kaushika Rishi. Okay, all of you listen carefully and follow properly, listening to it. Ata Shri Rama Raksha Stotram अस्य श्रीरामरक्षास्तोत्रमन्तस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमद्हनुमानकीलकम् श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः। स्क्रोल माताजी। अथ ध्यानम् ध्यायेत् आजानुबाहुं दुतशरधनुषं बद्धपद्मासनस्थम् पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्काररूढसीतामुखकमलमिल्लोचनं नीरदाभम् नानालङ्कारदीप्तं ददतमुरुजटामण्डलं रामचन्द्रम्। वर्स नंबर 1। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितम् सासितूणधनुर्बाण सासिर्तूण धनुर्बाणपाणिं नक्तं चरान्तकं स्वलीलया जगत्त्रातुं विभूतम् अजं विभुम् रामरक्षां पठेत् प्राज्ञ पापग्नीं सर्वकामदां शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुती घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। माताजी जस्ट थोड़ा फॉन्ट बड़ा करो। जिह्वां विद्यानिधि पातु कंठं भरतवन्दितः स्कन्दौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापति पातु हृदयं जामदग्न्यजित् मध्यं पातु करध्वंसी नाभिं जाम्बदवाश्रयः just to see the previous shloka 7 whether it is over. Yes, 8 सुग्रीवेश कटी पातु शक्तिनी हनुमत् प्रभुः ऊरु रघुत्तम पातु रक्ष कुल विनाश कृतः जानुनी सेतु कृत पातु जंगे दशमुखान्तकः पादौ विभीषण श्रीद पातु रामोऽखिलं वपुः
एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सच्चिरायुसुखी पुत्री विजयी विनयी भवेत्। एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सच्चिरायु सुखी पुत्री विजयी विनयी भवेत्। पाताल भूतल व्योम चारिणश्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनाम्यभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरौ न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्ताः सर्वसिद्धयः। वज्रपञ्चरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्ष्माम् इमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् स नः प्रभुः। तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकुलनिहन्तारौ त्रायेतां नो रघूत्तमौ। आत्तसज्जधनुषा विशुस्पृशा वक्षया शुगनिषङ्ग सङ्गिनौ रक्षणाय मम राम लक्ष्मणावगतपति सदैव गच्छताम्। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे।